अस्य श्रीशनैश्चरकवचस्तोत्रमहामन्त्रस्य काश्यप ऋषिः, अनुष्टुप् छन्दः, शनैश्चरो देवता, शं बीजं, वां शक्तिः, यं कीलकम्। मम शनैश्चर प्रसाद सिद्ध्यर्थे जपे विनियोगः। शनैश्चरः शिरो रक्षेत् मुखं भक्तार्तिनाशनः, कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः, कृष्णां गोनासिकां रक्षेत् कर्णं मे च शिखण्डिजः, भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः, पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा, कटिं मे विकटः पातु ऊरू मे घोररूपवान्, जानुनी पातु दीर्घौ मे।